नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणा विरचितात् सारावली इति ग्रन्थात् 18 अध्यायात् समुद्धृतः पञ्चग्रहयोगनिरूपणमेव अहमत्र करिष्यामि। अत्र पञ्चग्रहयोगे आगताः ग्रहाः 4 शुभग्रहाः, 1 पापग्रहश्च। शुभग्रहाः के के भवन्ति? शुभग्रहेषु चन्द्रः, चन्द्रपुत्रः, बुधः, गुरुः, शुक्रश्च। पापग्रहे आदित्यश्च अन्तर्भवति। येषां योगे जातः नरः सुयोगवान् भवति। अत्यन्तं समीचीनरीत्या अस्य योगस्य अस्य फलभागः आचार्येण अत्र विवृणोति। भवन्तः श्लोकमिमं पठन्तु। यन्त्रज्ञो बहुविभवो नृपसचिवो दण्डनायकोऽपि वा ख्यात शुभकीर्तियुतो बुधेन्दुरविजीव शुक्रैश्च। अस्य श्लोकस्य सारांशः ईदृशरीत्या एव आचार्यः विवृणोति। योगेऽस्मिन् जातः नरः यन्त्रज्ञः भवति। यान्त्रिकविषयेषु अस्य ज्ञानं वर्तते। अगाधपण्डितः भवति सः यान्त्रिकविषये। अत्र धातोः अत्र लग्नस्य स्थितिमनुसृत्य अत्र यान्त्रिकविषयज्ञानम् अवगन्तुं शक्यते। यदि लग्नः जलराशिं वर्तते तर्हि सः जलयान्त्रिकविषयेषु नौगादि महानौगादि यान्त्रिकविषयेषु समर्थः भवति। यदि वायुराशिषु वर्तते तर्हि सः व्योमविभागे सः अत्यन्तं समर्थः भवति, शिल्पी इति रीत्या। इत्थं लग्नस्य स्थितिमनुसृत्य एव अस्य टेलेण्ट् अथवा अस्य पाण्डित्यम् अवगन्तुं शक्यते इत्यर्थः। सः बहुविभवः भवति। बहवः विभवः यस्य सः बहुविभवः। अस्य धनागममार्गः बहुप्रकारेण वर्तते इत्यर्थः। पुनश्च सः अतिसम्पन्नः भवति। उदाहरणत्वेन मम अवस्थापि भवन्तः चिन्तयन्तु। अहं ज्योतिषी भवति, ज्योतिषवृत्तिमेव व्यापृतः भवामि। ज्योतिषविषयम् अभिभाव्य अहं रत्नशास्त्रविषये, रुद्राक्षविषये, वास्तुविषये, चैनीस् फेङ्ग्शुयि इति वास्तुविषये, न्यूमरोलजि संख्याशास्त्रविषये, भारतीयवास्तुविषये च अहं निष्णातः भवति। अतः मम नानाप्रकारेण धनस्य आगमः भविष्यति इत्यर्थः। अतः एव बहुविभवः इति वाक्येन अवगन्तुं शक्यते। पुनः सः व्यक्तिः नृपसचिवः भवति। सः नृपस्य सचिवः भवति। सः राजमन्त्री भवति। सः राज्ञः अपि उपदेशं दातुं प्रभवः भवति। अयं नरः इत्यर्थः। सुयोगः भवति, यशः योगः। पुनः सः दण्डनायकः भवति। सः दण्डस्य नायकः, दण्डनायकः। सः दण्डविषये नेतृत्वम् आवहति इत्यर्थः। पुनः सः ख्यातः भवति। ख्यातिः अस्य अस्ति इति ख्यातः। सः अतिप्रशस्तः भवति। पुनः सः कीर्तियुतः भवति। सः कीर्त्यायुधः भवति। कीर्त्यायुधः, कीर्तियुधः। अस्य सत्कीर्तिः दिगन्तरेषु एव प्रचरिष्यति इत्यर्थः। एषः सुयोगः भवति। अस्य योगेऽस्मिन् जातः नरः अतीव भाग्यशाली भवति इत्यर्थः। धन्यवादः।